कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः। सागरोत्तारकः प्राज्ञो रामदूत प्रतापवान्। वानर केसरी पुत्रः सीताशोकनिवारकः। अञ्जना गर्भसम्भूतो भालार्क सदृशाननः। विभीषण प्रियकरो दशग्रीवकुलान्तकः। लक्ष्मण प्राणदाता च वज्रकायो महाद्युतिः। चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः। अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः। लङ्किणी भञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः। गन्धमादन शैलस्थो लङ्कापुरविदाहकः। सुग्रीव सचिवो धीरः शूरो दैत्यकुलान्तकः। सुरार्चित।